आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोस्तुते। जन्मनिच्चिन तल्लिदंड्रुलकु ज्ञानमु प्रसादिंचिन महारुषुलकु गुरुवुलकु पेद्दलकु वंदनं चेद्दां। మా తల్లిగారి మేనమామగారు ఋషితుల్యులు మహానుభావులు మహాసౌరోపాసకులు అయిన బ్రహ్మశ్రీ శ్రీ శ్రీకారం వీరరాఘవయ్య శాస్త్రి తాతగారికి నమస్కారాలు అర్పిద్దాం। శ్రీకారం వంశజనితం శ్రీ మహాసౌరోపాసకం वेदज्ञानविदं वंदे वीरराघवशास्त्रिणं। आपदलु बापि अभिवृद्धि नंदजेसि मंत्रबलमुनु जपशक्ति महिमजूपी माधुवंशंबु निलिपिन मान्यगुरुनी अनघु వీర రాఘవ శాస్త్రిన్ ప్రణుతి సేతు। శ్రీ శ్రీకారం వీరరాఘవయ్య శాస్త్రి గారి ప్రియ శిష్యులు మా ప్రియ సోదరులు బ్రహ్మశ్రీ ముద్దా ప్రభాకర శాస్త్రి గారు ప్రముఖ సౌరోపాసకులు అపర యాజ్ఞవల్క్యులు ప్రథమ శాఖ వారికి సుపరిచితులు। ప్రథమ శాఖలో ప్రధాన పురోహితులుగా ఉంటూ స్మార్త పరీక్షాధికారిగా వెలుగొందుచు కణ్వరత్న విద్యా వాచస్పతి మొదలగు బిరుదములు పొంది సువర్ణ కంకణ పురస్కార గ్రహీతులు అయినటువంటి శ్రీ ముద్దా ప్రభాకర శాస్త్రి అన్నయ్య గారికి పాదాభివందనం చేస్తున్నాం। ఓం శ్రీ సూర్యనారాయణ పరబ్రహ్మణే నమః। శ్రీమద్ మహాభారతాంతర్గత సూర్యస్తవం శ్రీ ధర్మరాజకృతం। ధర్మజః ఉవాచ త్వం భానో జగతశ్చక్షుః త్వం ఆత్మా సర్వదేహినాం त्वं योनिः सर्वभूतानां त्वं आचारः क्रियावतां त्वं गतिः सर्वसांख्यानां योगिनां त्वं परायणं अनावृतार्गलद्वारं त्वं गतिस्त्वं मुमुक्षतां। त्वया संधार्यते लोकः त्वया लोकः प्रकाश्यते त्वया पवित्रीक्रियते निर्व्याजं पाल्यते त्वया। त्वामुपास्थायि काले तु ब्राह्मणा वेदपारगाः स्वशाखा विहितैः मन्त्रैः अर्चयन्ति ऋषिगणार्चितं। तव दिव्यं रथं यान्तं अनुनायान्ति वराद्धिनः सिद्धचारणगन्धर्वाः यक्षगुह्यकपन्नगाः त्रयस्त्रिंशश्च वै देवाः तथा वैमानिका गणाः सोपेन्द्राः समहेन्द्राश्च त्वामिष्ट्वा सिद्धिमागताः। उपयान्ति अर्चयित्वा तु त्वां वै प्राप्तमनोरथाः दिव्यमन्दारमालाभिः तूर्णं विद्याधरोत्तमाः। गुह्यः पितृगणाः सप्तये दिव्याये च मानुषाः ते पूजयित्वा त्वामेव गच्छन्त्यासु प्रधानताम्। वसवो मरुता रुद्राये च साध्यः मरीचिपाः वालखिल्यादयः सिद्धाः श्रेष्ठत्वं प्राणिनां गताः। सब्रह्मकेषु लोकेषु सप्तस्वपि अखिलेषु च
न तदनुभूतमहं यन्ये यदार्कात् अतिरिच्यते संति चान्यानि सत्वानि वीर्यवन्ति महान्ति च न तु तेषां तथा दीप्तिः प्रभावो वा यथा तव ज्योतींषि त्वयि सर्वाणि त्वं सर्वज्योतिषां पतिः त्वयि सत्यं च तत्त्वं च सर्वे भाश्च सात्विकाः त्वत्तेजसा कृतं चक्रं सुनाभं विश्वकर्मणा देवारीणां मदोयेन नासितः शार्ङ्गधन्वना त्वमादायां सुभिस्तेजो निदाघे सर्वदेहिनां सर्वौषधिरसानाञ्च पुनर्वर्षासु मुञ्चसि तपन्त्यन्ये दहन्त्यन्ये गर्जन्त्यन्ये तदा घनाः विद्योतन्ते प्रवर्षन्ति तव प्रावृषिरश्मयः न तथा सुखयन्ति अग्निः प्रावरान् कम्बलाः शीतवातार्धितं लोकं यथा तव मरीचयः त्रयोदशद्वीपवर्ती गोभिर्भासयसे महीं त्रयाणामपि लोकानां हितायैकः प्रवर्तसे तव यद्युदयो न स्यात् अन्धं जगदिदं भवेत् न च धर्मार्थकामेषु प्रवर्तेरन्मनीषिणः आधानपशुबन्धेष्टि मन्त्रयज्ञतपः क्रिया त्वत्प्रसादात् अवाप्यन्ते ब्रह्मक्षत्रविशाङ्गणैः यदः ब्रह्मणः प्रोक्तं सहस्रयुगसम्मितं तस्य त्वम् आदिः अन्तश्च कालज्ञैः परिकीर्तितः मनूनां मनुपुत्राणां जगतो मानवस्य च मन्वन्तराणां सर्वेषाम् ईश्वराणां त्वम् ईश्वरः संहारकाले प्राप्ते तव क्रोधविनिःसृतः संवर्तकाग्निः त्रैलोक्यं भस्मीकृत्यावतिष्ठते त्वद्दीधिति समुत्पन्ना नानावर्णा महाघनाः शैरावतासनयः कुर्वन्त्याभूतसंप्लवम् कृत्वा द्वादशादात्मानं द्वादशादित्यतां गतः संहृत्यैकार्णवं सर्वं त्वशोषयसि रश्मिभिः त्वाम् इन्द्रम् आहुः त्वं रुद्रस्त्वं विष्णुस्त्वं प्रजापतिः त्वमग्निस्त्वं मनःसूक्ष्मं प्रभुस्त्वं ब्रह्म शाश्वतम् त्वं हंसः सविता भानुः अंशुमाली वृषाकपिः विवस्वान्मिहिरः पूषा मित्रो धर्मस्तथैव च सहस्ररश्मिः आदित्यः तपनः त्वं गवां पतिः मार्ताण्डः अर्कः रविः सूर्यः शरण्यो दिनकृत्तधा दिवाकरः सप्तसप्तिः धामकेशी विरोचनः आशुगामी तमोघ्नश्च हरिताश्वश्च कीर्त्यसे सप्तम्याम् अथवा षष्ट्यां भक्त्या पूजां करोति यः अनिर्विण्णो अनहङ्कारी तं लक्ष्मीर्भजते नरम् न तेषां नापदः सन्ति नाधयो व्याधयस्तथा ते तवान् अन्यमनसः कुर्वन्ति अर्चनवन्दनम् सर्वरोगैर्विरहिताः सर्वपापविवर्जिताः त्वद्भावभक्ताः सुखिनः भवन्ति चिरजीविनः त्वं ममापन्नकामस्य सर्वातिथ्यं चिकीर्षितः अन्नम् अन्नपते दातुम् अभितः श्रद्धयार्हसि यचते अनुचराः सर्वे पादोपान्तं समाश्रिताः
మాఠరారుణ దండాద్యాస్తాన్ వందే అసనిక్షుభాన్ క్షుభయా సహిత మైత్రీ యాశ్చాన్యాం భూతమాతరః తాశ్చ సర్వా నమస్యామి పాంతు మాం శరణాగతం. శ్రీ సూర్యనారాయణ పరబ్రహ్మణే నమః.